तत्परा मूलाधारैकनिलया ब्रह्मगन्धिविभेदिनी मणिपूरान्तर्हृदया विष्णुगन्धिविभेदिनी आज्ञाचक्राङ्गलाटस्था रुद्रगन्धिविभेदिनी सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी कटिलता समशुचि षट्ककोटीर संस्थिता महाशक्ति कुण्डलिनी विसन्ततितनीयसी भवानी भावनागम्या भवारण्यपुटारिका भद्रप्रिया भद्रमूर्ति भद्र सौभाग्यदायिनी श्रीकरी शरच्चन्द्रनिवासना शातोदरी शातिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्फला शान्ता निष्कामा निरुपमा नित्यमुक्ता निराकारा निष्पञ्चपतिराश्रया नित्यशुद्धा नित्यबुद्ध्या निर्वज्या निरन्तरा निष्कणा निष्कलङ्का निरुपाधीश्वरीश्वरा निराकारा मदनी निर्मदा मदनाशिनी निश्चिन्ता निरङ्कारा निर्मोहा मोहनाशिनी निर्ममा महदादन्ती निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निलोभा लोभनाशिनी संशय संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निःश्रमा समात्मिका बन्धु कुष्म प्रज्ञा बाला लीला विनोदिनी सुमङ्गली सुगरी सुयशाया सुहासिनी सुवासिना प्रीता शोभना शुद्धमानसा बिन्दु तत्पर संतुष्टा पूर्वजा त्रिपुराम्बिका रसमुद्रा समाराध्या त्रिपुरा श्रीवङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी वेणीमुद्रा त्रिपिण्डेशी त्रिगुणाम्बा त्रिगुणका अनाभासिक चारित्रा वाची त्याज्यप्रदायिनी अभ्यासाची त्रयसज्ञा षड्वाचिकरूपिणी आराध्या करुणामूला श्रीमन् त्रिपुरसुन्दरी आबालगोपविता सर्वानुल्लङ्घशासना श्रीचक्रराजनिलया श्रीमन् त्रिपुरसुन्दरी आबालगोपविता सर्वानुल्लङ्घशासना श्रीचक्रराजनिलया श्रीमन् त्रिपुरसुन्दरी श्री शिवशक्तैकारूपिणी ललिताम्बिका एवं श्री ललिता देव्यां नाम्नां। കാണുന്നു.